ओम प्रणमामि। नमः। पठामः। ओम। भगवतमङ्गलम्। मित्रैः नमस्कृत्य तदुक्तिः परभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे यद्यत् तत्सकृत् स्मर्तव्यम्। तत्र नवो प्राणिष्वन्यत्र स्याम् इति सूत्रे अपि तत्र नयः अलोपः पठितः। ततः कुवतिप्रादयः इति सूत्रस्य आरम्भः कृतः। तत्र कु शब्देन सह समासः दृष्टः, कुपुरुषः इति रूपं साधितम्। ततः गतिसंज्ञकानां समासविषये इदानीम् आरम्भः जातः वर्तते। तदर्थम् ऊर्यादिचुडाचश्च इति गतिसंज्ञाविधायकं सूत्रं पठितम्। तत्रापि क्रमशः ऊर्यादिगणस्य एकस्य उदाहरणं दृष्टम्, ततः चिप् प्रत्ययान्तस्य उदाहरणं दृष्टम्, ततः डाच् प्रत्ययस्य उदाहरणं दृष्टम्। ततः वार्तिकमपि एकं पठितम्, कारिकाशब्दस्य उपसङ्ख्यानम् इति। ततश्च अनुकरणं चानिति परम् इति सूत्रं पठितम्। एवञ्च तत्र अनुकरणं चानिति परम् इत्यत्र अन्तिमा या पङ्क्तिः तस्याः पङ्क्तेः समन्वयनाय किञ्चित् इतोपि विचारः अपेक्षितः इति मया उक्तमासीत्। किमुक्तं तत्र नाम व्याख्यागतपङ्क्तिः नाम न चात्र इति शब्देन व्यवहिते क्रियायोगाभावादेव गतिसंज्ञा न भविष्यति। तत्किम् अनिति परग्रहणेन इति वाच्यम्। नाम एवं न वक्तव्यम्। कुतः? यथा कथञ्चित् क्रियायोगसत्त्वात्, नाम क्रियायाः योगः एतेन सह अस्ति एव। वाक्यं कृतं चेदपि क्रियया योगः अस्ति एव। नाम इति शब्दः परे अस्ति चेदपि क्रियायाः योगः अस्ति एव। तर्हि ते प्राग्धातोः इत्यस्य का गतिः चेत् ते प्राग्धातोः इति सूत्रं तु ते के गत्युपसर्गाः नाम गत्युपसर्गसंज्ञकाः ये सन्ति ते धातोः प्रागेव प्रयोज्याः न तु परतः इति प्रयोगनियमपरमेव नाम प्रयोगेषु नाम गतिसंज्ञकयुक्ताः ये प्रयोगाः सन्ति तेषु अपि च उपसर्गसंज्ञकैः युक्ताः ये प्रयोगाः सन्ति नाम गतिसंज्ञकैः युक्ताः ये प्रयोगाः सन्ति अपि च उपसर्गसंज्ञकैः युक्ताः ये प्रयोगाः सन्ति तेषु पूर्वमेव एते स्युः न तु परतः। एवं खलु? यथा गतिसंज्ञकस्य तदेव पठितमेव खलु अस्माभिः। यथा शुक्लीकृत्य अस्ति। तर्हि तत्र च्विप्रत्ययान्तस्य गतिसंज्ञा भवति ऊर्यादिचुडातश्च इत्यनेन। तर्हि च्विप्रत्ययान्तः सः पूर्वमेव योजनीयः, परः न योजनीयः। अपि च उपसर्गः यः अस्ति सः पूर्वमेव योजनीयः, परः न योजनीयः, सः परे न भवतु इति। तत्प्रयोगेषु तन्नियमार्थम्। यत्र तु प्रयोगे एतेषां योजनप्रसङ्गः नास्ति, यत्र प्रकारान्तरेण वाक्ये एते लब्धाः वर्तन्ते, यथा घाट् इति कृत्वा निरिष्ठीवत्, तर्हि तत्र तु क्रियया सह सम्बन्धः एतेषां भवत्येव, क्रियायोगत्वं भवत्येव। अतः तत्र क्रियया योगे सति तत्र उच्यते। नाम इति शब्दः यदि परे भवति तदा
एतेषां गतिसंज्ञा न भवति। एवम् एतदेव उक्तं खलु केन? अनुकरणं च निति परम्। अनुकरणं गतिसंज्ञं स्यात् इति परं वर्जयित्वा, नाम इति यदा परे न भवति तदा, एवं खलु? ओम। तदेव अतः एव प्रकृते त्वा इत्यस्य स्थाने ल्यप् न भवति। कुतः? समासाभावः इति मध्ये अस्ति, परन्तु क्रियया तु योगः अस्ति इति अर्थः अस्ति। अस्तु, एतावान् विचारः अत्र वर्तते। भवतु, अग्रे गच्छामः। आमाम्। विषयः यदि स्पष्टः, नाम मूलः विषयस्तु स्पष्टः एव, व्याख्यात्र अतिरिक्तं किमपि उक्तं तदस्माभिः विचारितम्। अग्रे सूत्रमस्ति आदरानादरयोः सदसति। आदरानादरयोः सदसति। आदरानादरयोः सदसति। आदरानादरयोः सप्तमी विभक्तेः द्विवचनं भवति। आदरश्च अनादरश्च, आदरानादरौ तयोः, आदरानादरयोः, सत् असत्, सच्च असच्च, सच्च असच्च, सदा सती, सदा सती। प्रथमा विभक्तेः द्विवचनं, पितरेतरयोगद्वन्द्वः अत्र अस्ति। गतिसंज्ञा विधायकमेव इदं सूत्रं वर्तते। कथयति सदिति असदिति च अव्यये, नाम एतद्वयम् अव्ययं वर्तते, सत् असत् इति। आदर नाम सत्कारार्थे विद्यमानम् इदम् अव्ययम्, अव्ययद्वयम्। सत्कारार्थे सत् इति, असत्कारार्थे असत् इति अर्थः। सदिति असदिति च अव्यये आदरानादरयोः क्रमेण यथासंख्या विद्यमाने गतिसंज्ञके स्तः इत्यर्थः। नाम आदरार्थे विद्यमानः विद्यमानं सत् इति अव्ययम्, पुनः अनादरार्थे विद्यमानम् असद् इति अव्ययम् गतिसंज्ञां भजते। कदा? क्रियायोगे इत्येव किल। क्रियायोगे क्रियायोगे सति। अस्तु, यतः तस्य क्रियायोग इत्यस्य अनुवर्तनम् अस्ति एव इत्यर्थः। उदाहरति किं? सत्कृत्य आदरं कृत्वा इत्यर्थः, एवं किल। सत् इत्यस्य गतिसंज्ञा कुगतिप्रादयः इत्यनेन समासः तावदेव समाप्तम्। असत्कृत्य अनादरं कृत्वा इत्यर्थः। गतिसमासे क्तो लिप्, तः स्थाने लिप्, समासेन पूर्वे क्तो लिप्, तावदेव समाप्तम्, अन्यत् किमपि नास्ति। ज्ञायते? आमाम्। अग्रिमं सूत्रम् भूषणेलम्। भूषणेलम् भूषणेलम् भूषणे अलम्। भूषणे सप्तमी विभक्तेः एकवचनम् अस्ति। अलम् इति अव्ययपदम् अस्ति। गतिः, क्रियायोगे निपाताः इति सर्वं लभ्यते। अस्तु, किं कथ्यते इति चेत् भूषणे विद्यमानं अलम् इति अव्ययम् गतिसंज्ञकं स्यात् इत्यर्थः। भूषणं, भूषणे नाम तद् अलङ्करणे अथवा भूषिते अर्थे गम्यमाने खलु। किमुदाहरणम्? अलङ्कृत्य इति। भूषणे अलम् नैव, अलङ्कृत्य कथयति कटकादिधारणेन परिष्कारं कृत्वा इत्यर्थः। अलङ्कार सम्यक्तया कस्यचित् तत्र
कटकं कटकं नाम मुकुटं वा? मुकुटादिकं। पर्वतभागं मेखला मुकुटचक्रं वलयम् इत्यादि बहुषु अर्थेषु कटकशब्दः उपयुज्यते। तद्धारणेन कटकादि आदिशब्दः तत्र गृह्यते। तद्धारणेन परिष्कारं कृत्वा कटकादिधारणेन परिष्कारं कृत्वा इत्यर्थः। ओम। अलं भूषणेन भूषणे इति परिष्कारार्थः भवति वा? आभूषणं युद्धार्यते तदेव हिन्द्यां वदामः खलु सजा करके अलङ्कृत्य तस्य अलङ्करणं कृत्वा इत्यर्थः। परन्तु एषः कथयति किं कथयति? कटकादिधारणेन परिष्कारं कृत्वा इत्यर्थः। कीदृशः परिष्कारः अभिलषितः? नाम तस्य भूषणस्थितिं कृत्वा इत्यर्थः। तं सम्यक्तया अलङ्कृत्य तस्य सम्यक्तया मेकअप कृत्वा इत्यर्थः इति अस्ति सूत्रं तस्य च उदाहरणं। यः उपनेत्रं धारयति तस्य कृते तु नास्ति न तत्र भूषणार्थः न गम्यमानः किल? आम्, सः नेत्रदोषविरहः धारयति। तत्र भूषणार्थः नास्ति। वधूम् अलङ्कृत्य मण्डपम् आनयति। तदे अलङ्कृत्य वलयादिकं सर्वं धृत्वा धारयित्वा पाणिग्रहसंस्कारार्थं मण्डपम् आनयति। किमपि भिन्नभिन्नस्थलेषु प्रयुक्तं। सैनिकाः युद्धार्थं राजानम् अलङ्कृत्य अग्रे प्रेषयन्ति अथवा तदेव राज्ञी राजानम् अलङ्कृत्य युद्धाय प्रेषयति। शस्त्रैः अलङ्कारो वा तिलकादिभिः अलङ्कारो वा कथञ्चित् वा एवं किल? भूषणे किम् अग्रे कथयति? अलङ्कृत्वा ओदनं गतः इत्यस्ति। ओदनमानीतुमिति प्रकृते अलमिति भूषणार्थे नास्ति, पर्याप्त्यर्थे वर्तते। अलङ्कृत्वा ओदनं गतः, ओदनम् अलङ्कृत्वा गतः, ओदनं पर्याप्तं सम्यक् भुक्तं मया, सम्यक् भुक्तम् अलम् पर्याप्तम् इति कृत्वा गतः इत्यर्थः। तर्हि प्रकृते अलम् इति भूषणार्थे नास्ति इति कृत्वा अलङ्कृत्य तस्य गतिसंज्ञा एव न भवति। गतिसंज्ञा भावे कुवतिप्रादयः इत्यनेन समासो न भवति। समासाभावे च कृत्वा इति क्वा तथैव तिष्ठति, न तु तत्र ल्यप् भवति इत्यर्थः। अयं भेदः कथयति अग्रे पर्याप्तम् इत्यर्थः मूले खलु? पूर्वमपि आगतम् अलमिति पर्याप्त्यर्थग्रहणम्। अस्तु। अनुकरणम् इत्यादि त्रिसूत्री स्वभावात् कृञ् विषया। किं किम् अनुकरणम् च इति परम् आदरानादरयोः सदसति भूषणेदम् इति नाम एतत् सूत्रत्रयम् क्रमेण वर्तते। क्रियविषया नाम किं कथयति? क्रिययोगे एव भवति इत्यर्थः। क्रियधातोः योगे एव एतत् त्रिसूत्री अस्ति इति। वस्तुस्तु संकोचे प्रमाणाभावात् धात्वन्त्रयोगेऽपि त्रिसूत्री प्रवृत्तिर्युक्ता। संकोचे कः संकोचः? नाम अन्येषां धातूनां योगे न प्रवर्तते इदं सूत्रत्रयम्, परन्तु
क्रियः धातोः योगे एव प्रवर्तते इति यः सङ्कोचः कृतः, नाम धातु योगस्य यः क्षेत्रं सङ्कुचितं सङ्कोचः कृतः, तत्र प्रमाणं नास्ति यत्किमपि। प्रमाणं नास्ति। ऋषिवचनं तत्र प्रमाणरूपं नास्ति, प्रयोगाः एव प्रमाणरूपाः स्युः कदाचित्, नाम व्यवहृतः प्रयोगः एव प्रमाणरूपः। प्रमाणाभावात् धात्वन्तरयोगेऽपि, नाम अन्येषां धातूनां योगेऽपि एषा त्रिसूत्री या अस्ति तस्याः प्रवृत्तिः भवितुम् अर्हति। किमुक्तं? धात्वन्तरयोगेऽपि त्रिसूत्री प्रवृत्तिर्युक्ता, नाम प्रयोगं दृष्ट्वा न एषा त्रिसूत्री भवितुम् अर्हति इति। एवं खलु? आम्। अत एव अलं भुक्त्वा ओदनं गतः इति वृत्तिकृता प्रत्युदाहृतम्। प्रत्युदाहरणं तु अत एव अलं भुक्त्वा ओदनं गतः। अत्र भुजधातोः प्रयोगः कृतः अस्ति, अलम् इति पर्याप्त्यर्थे अस्ति। अतः यदि अन्यस्य धातोः प्रयोगः एव न स्यात्, अथवा अन्यस्य धातोः प्रयोगः अस्याः त्रिसूत्र्याः विषयः एव न स्यात्, तर्हि प्रकृते भुजधातोः प्रयोगमपि किमर्थं कुर्यात्? क्व प्रत्युदाहरणे? गमधातुः अपि सद्यः अत्र भुजधातुः अस्ति, गमधातुः अस्ति वा? गतः इति। गतः तु भिन्नः विषयः, तस्य अन्वयः अन्यत्र। अतः यदि भुजधातुः अलं भुक्त्वा, यदि भुजधातुः अस्य सूत्रस्य विषय एव न स्यात्, तर्हि प्रत्युदाहरणकथनवेलायां वृत्तिकारः अलं भुक्त्वा ओदनं गतः इति कुतः वदेत्? सोऽपि अलङ्कृत्वा ओदनं गतः इत्येव वदेत्, परन्तु तथा न उक्तम्। तर्हि तस्यापि अभिप्रायेण इदं ज्ञायते यत् प्रकृते क्रियः एव विषये इयं त्रिसूत्री प्रवर्तते इति नास्ति। क्रियधातु भिन्नस्थले अपि अस्याः त्रिसूत्र्याः प्रवृत्तिरस्ति इत्यर्थः। अतः अलं भुक्त्वा प्रकृते इदं प्रत्युदाहरणं तस्य युज्यते इत्यर्थः। ज्ञायते? किम् अधुना पृच्छ, किं गत इति? किम् गतः इति अपि अस्ति, तर्हि कर्तुः एव। कर्तुः कर्त्रा अन्वेति कः? अस्य कः अन्वेति? गमधातुः अपि प्रयोगः अस्ति तेन। कुत्र अस्ति गमधातोः प्रयोगः? गतः इति। गतः इत्यस्य अन्वयः कुत्र? अलम् इत्यनेन सह अस्ति वा? इत्यनेन नास्ति, कर्त्रा अस्ति। कर्त्रा अस्ति, अतः तस्य सम्बन्धः अत्र न योजनीयः। अलं गत्वा इति किमपि स्यात् तर्हि वक्तुं शक्नोति वा? तथा तु नास्ति खलु? तथा नास्ति। पर्याप्तम्। स्पष्टम्? आमां, गतिसंज्ञा अपि नास्ति। अग्रे गच्छामः। आमाम्। अग्रे कथयति किम्? सूत्रं कथयति। सूत्रमस्ति अन्तरपरिग्रहे इति अस्ति। सूत्रे पदद्वयम् अन्तः इति अव्ययम् इदं भवति। अपरिग्रहे न परिग्रहः अपरिग्रहः न तत्पुरुषसमासः वर्तते। सूत्रार्थस्तु नोक्तः अस्माभिः ज्ञातव्यः। तत्र च कथयति व्याख्याता किम्? अपरिग्रहे वर्तमानम् अन्तर् इति अव्ययम् गतिसंज्ञकम् स्यात्। कस्मिन् अर्थे? अपरिग्रहे इत्यस्मिन् अर्थे विद्यमान खलु? आमाम्। अपरिग्रहः नाम यस्य स्वीकारः
अपरिग्रह नाम अस्वीकारः। अस्वीकारः। तादृशा स्वीकारार्थे गम्यमाने अथवा अपरिग्रहार्थे गम्यमाने अन्तः इति अव्ययस्य गतिसंज्ञा भवति। तेन अयं तु विषयः स्पष्टः भवति, नाम अस्मिन् अर्थे भवति, नाम अपरिग्रहार्थे अस्य गतिसंज्ञा भवति, अन्यस्मिन् अर्थे तु अस्य गतिसंज्ञा न भवति इत्यर्थः। एवं खलु? हा, किमुदाहृतम्? अन्तर्हत्या इत्यस्ति। तत्र अन्तः इत्यस्य गतिसंज्ञा हत्वा इत्यस्य त्वास्थाने ल्यप् भवति। अस्य विग्रहः कथं भवति चेत् मध्ये हत्वा इति खलु विग्रहः अत्र कर्तव्यः। यथा नित्यसमासः, नित्यं क्रीडा जीविकयोः इत्यतः नित्यम् इत्यनुवर्तते इति उक्तमेव खलु। अतः मध्ये हत्वा नाम मध्ये तस्य यः अस्ति, यस्य सः हननं कृतवान्, तस्य मध्ये हननं कृत्वा ततः परं तं त्यक्त्वा अपरिग्रहः अस्ति खलु। परिग्रहः नाम तस्य स्वीकारः, तस्य ग्रहणं न कृतवान्, सः परिग्रहणं न कृतवान्, हतवान् तावदेव, स्वयं धावितः अथवा किमपि अन्यत्। अतः अत्र अन्तर्हन् क्त्वा गतिसंज्ञा समासः अन्तर्हन् ल्यप् ततः अनुदात्तोपदेशवर्णतितनोत्यादीनाम् अनुनासिकलोपो झलिकमिति इत्यनेन सूत्रेण हन् इति धातोः अनुनासिकस्य न वर्णस्य लोपः भवति। अन्तर्ह ततः तुगागमः ह्रस्वस्य विधिवृद्धुक्। अतः अन्तर्हत्य इति प्रयोगः सिद्ध्यति। प्रकृते अवधानं कर्तव्यं यत् अन्तर् इति शब्दः अपरिग्रहार्थपरकः वर्तते। एवं किल? अपरिग्रहः नाम अपरिग्रहणम्, अग्रहणम् इत्यर्थः। अपरार्थः मध्यार्थः अपि अस्ति। अन्तः इत्यस्य मध्यार्थः अपि अस्ति। एवम्, अतः एव उक्तं खलु मध्ये हत्वा इत्यर्थः। अर्थं मूले एव उक्तवान् खलु, मध्ये हत्वा इत्यर्थः। अत्र परिग्रहार्थः न गम्यते, अपरिग्रहार्थः एव गम्यते खलु। तत्र कथयति अपरिग्रहे किम् अन्तर्हत्वा गतः। किं कथयति? अपरिग्रहे वर्तमानम् अन्तर् इति अव्ययं प्रत्युदाहरणे नाम प्रकृते अन्तर्हत्वा गतः, हतं परिगृह्य, तस्य अर्थः कथम् उक्तः? हतं परिगृह्य गतः इत्यर्थः। ग्रहणं कृत्वा नाम तस्य स्वीकारं कृत्वा गतवान् इत्यर्थः। नाम हतवान् आदौ, अनन्तरं तर्हि हत्वा तस्य ग्रहणं कृत्वा नीतवान्। अत्र परिग्रहार्थः गम्यमानः अस्ति। कस्य? अन्तरे इत्यस्य। अतः तस्य गतिसंज्ञा न भवति। गतिसंज्ञा न भवति चेत् समासोऽपि न भवति, समासः नास्ति, समासाने ल्यप् इत्यादिकमपि न भवति। अन्तर्हत्वा इत्येव वक्तव्यम्। अन्तर्हत्वा गतः, हतं परिगृह्य गतवान् इत्यर्थः। एवं खलु? एवञ्च तत्र
कथयति व्याख्याता। हत्वा गमनं हतम् अपरिगृह्य परिगृह्य वा भवति। एवं खलु। कस्यचित् हननं कृत्वा ततः गमनं यद् वर्तते तद्गमनं द्विधा एव सम्भवति। किम्? यः हतः तम् अपरिगृह्य नाम अगृहीत्वा अथवा परिगृह्य नाम गृहीत्वा एव भवति। तत्र आद्यम् उदाहरणम् नाम यत्र अपरिग्रहार्थः वर्तते नाम परिगृह्य न गच्छति, अपरिगृह्य एव गच्छति, तत् उदाहरणं भवति सूत्रस्य। एवं किल? आमाम्। द्वितीयं प्रत्युदाहरणम् इत्यर्थः। नाम यत्र परिग्रहार्थः नास्ति, अपरिगृह्य यत्र परिगृह्य सः गच्छति तत्तु प्रत्युदाहरणं भवति। तस्य उभयस्यापि अस्माभिः चिन्तनं कृतमेव। एवं खलु। अग्रे कथयति अपरिग्रह इति प्रयोगोपाधिरेव न तु श्रद्धा न तु वाच्यकोटिप्रविष्टम् इति। अपरिग्रहः इति शब्दः यः वर्तते सः प्रयोगोपाधिः एव, नाम सः प्रयोगः लाक्षणिकः प्रकृते वर्तते इत्यर्थः। न तु वाच्यकोटि प्रविष्टः, नाम मुख्यार्थकोटौ एषः न प्रविष्टः अस्ति इत्यर्थः। कः अपरिग्रहः? नाम तस्य ग्रहणम् अपरिग्रहणम् इत्यादि प्रकृते मुख्यं नास्ति, मुख्यं तु मारणम् अस्ति खलु। मारणम् अस्ति। अतः सः प्रयोगोपाधिरेव अस्ति, नाम लाक्षणिकः अस्ति इत्यर्थः। एषा प्रायः शेखरपङ्क्तिः इति भाति। पश्यामि एकवारम्। भूषणम् अन्तर्परिग्रहे आदरानादरयः ततः पाखण्डिनो इत्यादि सिद्धम् तत्पुरुषे हि यत्र अनन्यस्त कणे मनसि श्रद्धा प्रतीघाते नैव नैव तेन न। तर्हि प्रौढमनोरमायां स्यात् किमपि। अस्तु, भवतु। सद्यः अस्याः पङ्क्तेः समन्वयनं नाम अपरिग्रह इति प्रयोगोपाधिरेव। प्रयोगोपाधिः नाम एषः लाक्षणिकः अस्ति। अत्र अस्य लाक्षणिकार्थः ग्राह्यः। कस्य? अपरिग्रह इत्यस्य। न तु वाच्यकोटि प्रविष्टम्। नाम वाच्यकोटि नाम मुख्यार्थकोटौ अस्य प्रवेशः नास्ति। मुख्यं कार्यं तु अत्र हननम् इत्येव वर्तते। परन्तु हननं कथं? नाम हननं कृत्वा तं स्वीकृत्य गतवान् वा अस्वीकृत्य गतवान् वा इति अस्ति विषयः इत्यर्थः। हा, वदतु। किमपि वदन् आसीत्? यथा मारणं कृत्वा गुरुजी केचन धनादिकं लुण्ठनं कृत्वा नयन्ति। तर्हि किम्? तर्हि तु न शक्यते न। मारणं धनस्य न कृतं खलु। मारणं तु जनस्य कृतं। जनस्य मारणं कृत्वा तस्य धनस्य। हननं धनस्य न भवति, हननं तु प्राणवतः भवति न वा? आमाहं सापि। अतः तं स्वीकृत्य गताः चेत् न भवति गतिसंज्ञा। यदि तम् अस्वीकृत्य गताः तर्हि तु गतिसंज्ञा भवत्येव। एवं खलु इत्यस्ति विषयः। अग्रे किम्? अग्रिमं सूत्रं पश्यामः। सूत्रमस्ति कणे मनसि श्रद्धा प्रतीघाते। अनुवर्तयामः। अग्रिमं सूत्रं भवति कणे मनसि श्रद्धा प्रतीघाते। कणे मनसि श्रद्धा प्रतीघाते। कणे मनसि श्रद्धा प्रतीघाते। प्रथमं पदं कणे मनसि प्रथमान्तं, प्रथमाविभक्तेः द्विवचनान्तं। कथं तत्र विग्रहः?
कणे च मनश्च कणे मनसि श्रद्धा प्रतीघाते श्रद्धायाः प्रतीघातः श्रद्धा प्रतीघातः तस्मिन् श्रद्धा प्रतीघाते सूत्रार्थः ज्ञातव्यः कणे शब्दो मनश्शब्दश्च व्याख्या प्राकृत्य कणे इति यः शब्दः वर्तते एकारान्तः सः मनश्शब्दश्च मने मनसु इति शब्दश्च श्रद्धा प्रतिघाते गतिसंज्ञकौ स्तः श्रद्धायाः प्रतीघाते गम्यमाने गतिसंज्ञकः भवतः इदानीम् अस्तु कणे इति एकारान्तस्य गतिसंज्ञा भवति मनस् इत्यस्य शब्दस्य अपि गतिसंज्ञा भवति परन्तु कदा चेत् उक्तम् श्रद्धायाः प्रतीघाते श्रद्धार्थे एवं तर्हि प्रतीघातः कथं स्यात् नाम एवं तर्हि प्रतीघातः श्रद्धा प्रतीघातः इत्यस्य अर्थः यदि ज्ञातः स्यात् तदा विषयः स्पष्टः भविष्यति अतः कथयति किं कथयति अत्यन्ताभिलाषः श्रद्धा इत्यस्ति अतीव अभिलाषः यः भवति अभिलाषः नाम इच्छा या भवति सा श्रद्धा इति कथ्यते एवं खलु तस्याः निवृत्तिः नाम तस्याः इच्छायाः अथवा तस्याः श्रद्धायाः निवृत्तिः भवति प्रतीघातः एवं खलु निवृत्तिः वा पूर्तिः वा उदाहरणे स्पष्टी भविष्यति कणे हत्या इति अस्ति प्रयोगः गतिसमासे तो ल्यपु एवं खलु कणे हत्य पयः पिबति इति उदाहरणं दत्तम् नाम तृप्तिपर्यन्तं दुग्धस्य पानं करोति इत्यर्थः सम्यक्तया सन्तृप्तिः यावता न भवति तावत्पर्यन्तं सम्यक्तया गोशावकः गत्वा यावत्पर्यन्तं तस्य उदरं पूर्तिं न गच्छति तावत्पर्यन्तं पिबति अथवा कश्चन अन्योऽपि पुरुषो वा जनः वा यः कोऽपि वा इति अर्थः प्रकृते अस्य उदाहरणस्य वर्तते तर्हि प्रकृते कणे इत्यस्य श्रद्धा प्रतिघातार्थः वर्तते श्रद्धा नाम अभिलाषः तस्याः निवृत्तिः नाम इच्छायाः निवृत्तिः यावत्पर्यन्तम् इच्छायाः निवृत्तिः न भवति तावत्पर्यन्तं पिबति इत्यर्थः कणे हत्य पयः पिबति इति एवं खलु आम् एवं तर्हि इदम् उदाहरणं सिद्धं भवति मनोहत्य अग्रिमः प्रयोगः मनोहत्य पयः पिबति इति अनुषज्यते पयः पिबति इत्यपि अत्र योजनीयं तेन तदा उदाहरणं स्पष्टी भवति इति अत्रापि तद्वदेव मनोहत्य प्रकृते मनः यावत्पर्यन्तं सन्तृप्तं न भवति तावत्पर्यन्तं पयः पिबति इत्यर्थः केषाञ्चन उदरं पूर्णं भवति परन्तु मनः पूर्णं न भवति उदरं पूर्णं चेदपि खादन्तः एव भवन्ति अथवा पिबन्तः एव भवन्ति कुतः मनसः तृप्तिः न जायते अतः मनसः तृप्तिः भवतु एतावत्पर्यन्तं श्रद्धायाः प्रतिघातं यावत् पिबति इत्यर्थः अतः प्रकृते एतादृशार्थगम्यमाने मनस् इत्यस्य गतिसंज्ञा भवति गते उदाहरणेऽपि कणे इत्यस्य श्रद्धा प्रतिघातार्थे गम्यमाने गतिसंज्ञा भवति श्रद्धायाः च प्रतिघातः केवल कणे शब्दाधीनः एव अस्ति इति न एवं मनश्शब्दाधीनः एव अस्ति इति न हन धातोः प्रयोगे सति तत्र श्रद्धा प्रतिघातार्थः गम्यते हत्वा नाम प्रतिघातं कृत्वा इत्यर्थः गम्यते खलु
अत एव हन् धातोः एव प्रयोगः, न तु अन्यस्य धातोः प्रयोगः। हन् धातुस्तु सूत्रे नोक्तः, कथम् अत्र हन् धातुः योज्यते इति चेत् प्रतीघातार्थ स्पष्टीकरणाय अथवा प्रतिघातार्थस्य संगमनाय अत्र हन् धातुः स्वीकृतः। तादृशार्थे च गम्यमाने प्रकृते कणे अपि च मनस अनयोः गतिसंज्ञा भवति। गतिसंज्ञा चेत् गतिसंज्ञत्वात् समासः, समासश्चेत् क्त्वास्थाने ल्यप् इत्यादिगमायाति। कणे हत्या, मनो हत्या इत्यादयः प्रयोगाः भवन्ति। तर्हि विशिष्य छात्रैः विद्यार्थिनः कणे हत्य भोजनमेव न कुर्युः, परन्तु कणे हत्य पठेयुरपि। मनोहत्य दूरवाणीमेव न पश्येयुः, मनोहत्य पठेयुरपि इति प्रयोगः सन्दर्भानुसारं कर्तुं शक्यते। मया तु एवमेव विनोदाय प्रयोगः उक्तः। यथा मनोनाशाय एवं नाशः न तु नासः। नस धातु हाँ जी, नस धातु प्रयोगः भवितुमर्हति। स तत्र तालव्य वा अथवा दन्त्यः वा? शालव्यः हाँ? शालव्यः। शालव्यः किं भवति भो? शालव्य इत्यस्य शब्दस्य को अर्थः? तालव्यः भवति, तालव्यः। सकारः न वक्तव्यते, श इति वक्तव्यः खलु। हा, किं कथयति, कथयतु। तर्हि यथा मनोहत्य, तर्हि नाशयित्वा। हाँ जी, नाशयित्वा वदामः, नाशयित्वा। नाशधातोः अत्र प्रयोगः नास्ति, प्रयोगवशादेव प्रयुक्तं तादृशस्थले। मनोनश्य इति किमपि भवान् वक्तुम् इच्छति खलु। मनोनश्य इति भवतु। हन् धातुः किमर्थम्? हन हिंसागत्योः भवति खलु। हन हिंसागत्योः भवति धातोः अर्थः। नश इत्यत्र नश अदर्शने इति धातुः अस्ति। यद्यपि अत्र धातुः न निर्दिष्टः, तथापि प्रकृते हन् धातुः व्यवहृतप्रयोगवशात् ग्राह्यः। प्रयोगः तथा व्यवहृतः, अतः अस्माभिः व्याख्यातः। एवं खलु। यतः प्रकृते क्रियायोगे इत्येव उक्तम्। आम्, हन् धातुयुक्तः कश्चन हन् धातुना सह समासः यत्र हन् धातुना सह यस्य अन्यस्य धातोः अर्थसाम्यं वर्तते, सः धातुः गृहीतुं शक्यते खलु। यतः क्रियायोगे एतावदेव उक्तं, परन्तु तत्र श्रद्धाप्रतिघातार्थः गम्येत तावदेव इत्यस्ति। हन् धातुः प्रयोगः एव कर्तव्यः, अन्येषां न कर्तव्यः इति न वदामः। प्रयोगद्वारा श्रद्धाप्रतिघातार्थः गम्येत। यतः हन् धातोः एव प्रयोगः इति अत्र तु तादृशः प्रसङ्गः नास्ति। प्रकृते तु क्रियायोगे इत्येव उक्तं। सा च क्रिया अत्र हन् इत्यनेन ज्ञाप्यते, हन् धातुना ज्ञाप्यते इत्यर्थः। एवं खलु। अग्रे पठामः। कथयति ननु समासे कृते कणे इति सप्तम्याः कथन्न लुक् खलु। नाम समासः यदा क्रियमाणः अस्ति तर्हि कणे इति सप्तम्यन्तं खलु तत् श्रूयते। तत्र सप्तम्याः लुक् कुतो न? कणहत्य इति कुतः न उच्येत इत्यतः कणे शब्द इति। कणे शब्दः सप्तमी प्रतिरूपकः निपातः
अभिलाषातिशये वर्तते इति। खलु विभक्तिप्रतिरूपकम् अव्ययम् अस्ति एतत् किम् कणे नाम सप्तमी विभक्तिप्रतिरूपकम् अव्ययम् अस्ति। अतः अव्ययत्वात् अस्य एदन्तत्वं सिद्ध्यति। एदन्तत्वात् अत्र सप्तमी नास्ति। सप्तमी नास्ति इति कृत्वा तस्याः लुक् अपि न शङ्कनीयः। एवं खलु प्रतिरूपकः न जातः भगिनि। प्रतिरूपकः नाम कानिचन अव्ययानि तथा वर्तन्ते तेषां विभक्तिप्रतिरूपकत्वं भवति। एतद् अव्ययप्रकरणे स्त्रीलिङ्गप्रकरणात् पूर्वम् अव्ययप्रकरणम् अस्ति, तत्र एषः विषयः चर्च्यते, तत्र द्रष्टुं शक्यते। सप्तमी प्रतिरूपकः विभक्तिरूपकाः अपि विभक्तिरूपकाणि अपि अव्ययानि भवन्ति। यथा प्रायेण, तत्र प्रायेण का विभक्तिः एतादृशप्रयोगः क्व श्रूयते नाम टा स्थाने इनादेश रामेण इतिवत्। रामेण इतिवत् प्रायेण इत्यपि जायते खलु, तद्वत् श्रूयते खलु। नाम तृतीया विभक्तिवत् तत्र प्रयोगः सः श्रूयते। कदाचित् तृतीयायाः अर्थोऽपि तत्र विद्यमानः भवति, परन्तु अव्ययत्वं भवति तस्य विभक्तिप्रतिरूपकत्वात्। नाम यथा विभक्तेः रूपं भवति तद्वदेव एतेषामपि अव्ययानां रूपं भवति, परन्तु ते अव्ययरूपाः एव भवन्ति। स्वरादौ पठ्यन्ते ते विभक्तिप्रतिरूपकाश्च शब्दाः ये सन्ति तेषाम् अव्ययसंज्ञा भवति इति अव्ययप्रकरणे द्रष्टुं शक्यते। स्वरादिनिपातम् अव्ययम् इति गणपाठसमये इदं वचनं पठ्यते। एवं खलु? स्पष्टम्? आमां स्पष्टम्। अग्रे कथयति मनःशब्दोऽप्यत्रैव इति। मनःशब्दः अपि अत्र एव नाम अभिलाषातिशये प्रयुज्यते इति वा? मनोहत्या, परन्तु मनोहत्या इत्यत्र तु तस्य तु सा समस्या नास्ति खलु। अतः मनःशब्दोऽप्यत्रैव इति किमर्थम् उक्तवान्? इस तरह मनोहत्वा मन की प्रवृत्ति को रोक करके में भी श्रद्धा प्रतिघात अर्थ होने के कारण गतिसंज्ञास्तु तदेव मनःशब्दः अपि अत्र गतिसंज्ञकः भवति इत्यर्थः। तस्य संदर्भे तु एतादृशः विभक्ति लोपादि विषयकः क्लेशः नास्ति। तथा पूर्वमुक्तं नाम सप्तम्यन्तस्य कण इत्यस्य सप्तम्याः लोपः स्यात्। कणहत्या इति कुतः न प्रयुज्यते चेत् तत्र उच्यते भोः विभक्तिप्रतिरूपकम् एकारान्तम् इदमव्ययं वर्तते इत्यर्थः। द्वितीयं सूत्रे अपि एवमेव अस्ति। द्वितीयं सूत्रे वा द्वितीये सूत्रे वा? न, द्वितीयं कारणं वदति। किं कारणं? यथा अत्र कणे मनसि इति अस्ति, तर्हि सूत्रे अपि एदन्तत्वमेव गृहीतम्। तदेव अव्ययत्वादेव एदन्तत्वं गृहीतं खलु। तस्य अव्ययत्वम् अस्ति अतः गृहीतम्। ततः एव ज्ञायते। आमां स्पष्टम्। अग्रिमं सूत्रं पश्यामः। आम्। अग्रे सूत्रं वर्तते पुरोव्ययम्। पुरोव्ययम् पुरोव्ययम् पुरः इति प्रथमं पदमस्ति अव्ययरूपम्। पुरस् इति तस्य मूलस्थितिः भवति। तकारस्य ऋत्वविसर्गादिकं कृत्वा पुरः इति सिद्ध्यति। अव्ययम् इति प्रथमान्तम्। एवं खलु? एवं तर्हि कथयति पुरः इति यद् अव्ययं वर्तते तस्य क्रियायोगे गतिसंज्ञा भवति तावदेव।
इत्येव उक्तं खलु व्याख्यात्रयमुच्यते वा नैव भोः अस्माभिः गतसूत्रे कश्चन विचारः त्यक्तः खलु व्याख्यायाम् आमूजि कृतः एव परन्तु पठनीयः एकवारम् इतोपि पठनीयः अस्तु अस्तु अग्रिमस्य सूत्रस्य आरम्भः अनन्तरम् तर्हि किमुक्तं ननु श्रद्धाप्रतिघातस्य कथमिह अवगतिः इति अग्रे उच्यते श्रद्धावाचकशब्दाभावात् क्व प्रकृते कणे हत्या मनोहत्या इत्यादिषु श्रद्धाप्रतिघातस्य अर्थस्य अत्र कथम् अवगतिः कथम् अवगमनं भवेत् अथवा कथम् अवगमनं भवति इति श्रद्धावाचकशब्दाभावात् श्रद्धावाचकः शब्दस्तु न प्रयुक्त एव कोऽपि यत्र अतः श्रद्धापि नास्ति मनसः घाते सति कथं वा पयःपानम् इत्यतः अभिलाषातिशये कणे शब्दः सप्तमी प्रतिरूपकः निपातः अभिलाषातिशये वर्तते इत्यर्थः कणे शब्दः इत्यनुषज्यते परावरयोगे च इति सूत्रेण त्वा क्व अत्र कणे हन् इति धातुना सह धातोः यः क्त्वा प्रत्ययः विहितः सः परावरयोगे च इत्यनेन सूत्रेण विहितः तच्च सूत्रं वयं कृत् प्रकरणे पठिष्यामः अभिलाषादिनिवृत्तिपर्यन्तं पयः पिबति इत्यर्थः एषः विषयः स्पष्टः कृत एव अस्माभिः अग्रे कथयति श्रद्धाप्रतिघाते किं प्रत्युदाहरणं ददाति कणे हत्वा गतः एवं खलु अत्र श्रद्धाप्रतिघातार्थः नास्ति सूक्ष्मतण्डुलावयवः कणः तद्विषये हत्वा गतः इत्यर्थः एवं खलु प्रकृतश्रद्धाप्रतिघातार्थः नास्ति सूक्ष्मतण्डुलावयवः कणः अस्ति तद्विषये हत्वा गतः नाम तस्य तावतः एव कणस्य हननं कृत्वा गतः एवं खलु परन्तु हननम् इत्यस्य मारणम् इत्यर्थः तु न ग्राह्यः इति अहं चिन्तयामि हत्वा नाम हिंसागत्योः इति उक्तं खलु अनहिंसागत्यो नाम तस्य किमपि काञ्चित् गतिविशेषं कृत्वा गतः तस्य कणस्य तत्कणम् उत्थाप्य गतो वा अथवा तत्कणं स्वीकृत्य कस्मिंश्चित् उचिते स्थाने संस्थाप्य गतो वा इत्यर्थः नाम अत्र श्रद्धाप्रतिघातार्थः नास्ति अतः कृत्वा तत्र अस्य गतिसंज्ञा अपि न भवति गतिसंज्ञा नास्ति यदि तर्हि समासोऽपि न भवति अतः श्रद्धाप्रतिघातार्थः यत्र अस्ति तत्रैव अयमर्थः तत्रैव गतिसंज्ञत्वाच्च समासः गतिप्रादयः इत्यनेन प्रकृते तु निमित्तापाये नैमित्तिकस्याप्यपायः गतिसंज्ञा एव नास्ति तर्हि समासोऽपि नास्ति इत्यर्थः एवं किल मनो हत्वा गतः अत्रापि मनः इत्यस्य गतिसंज्ञा नास्ति कुतः विषपानादौ मनः प्रवृत्तिं प्रतिबध्य गतः इत्यर्थः खलु विषपानादौ नाम विषपानं यदा कर्तुम् इष्टं तदा मनः प्रवृत्तिं प्रतिबध्य मनः प्रवृत्तिः या वर्तते तस्याः प्रवृत्तेः प्रतिबन्धनं कृत्वा गतवान् इत्यर्थः नाम विषपानं न कृतवान् नाम प्रकृतेऽपि विषपानादौ तस्य श्रद्धाप्रतिघातत्वं नास्ति मम यावत्पर्यन्तं सन्तृप्तिः न स्यात् तावत्पर्यन्तं मया विषपानं कर्तव्यम् इति कस्यापि एवं रीत्या प्रवृत्तिः भवति वा
न भवति। नास्ति नास्ति यदि तर्हि प्रकृते श्रद्धाप्रतिघातार्थोऽपि नास्ति। श्रद्धाप्रतिघातार्थः नास्ति इति कृत्वा मनसि इत्यस्य गतिसंज्ञापि नास्ति। गतिसंज्ञाभावे समासादि प्रसङ्गोऽपि नास्ति इत्यर्थः। एवं खलु? ओ, अवगतः विषयः? प्रत्युदाहरणस्थः विषयोऽपि अवगतो वा? यथा तस्य श्रद्धाप्रतिघातः नास्ति, तर्हि तस्य नाम श्रद्धा अस्ति, कुत्र श्रद्धा अस्ति? यथा प्रत्युदाहरणे। प्रत्युदाहरणं विषपाने कस्य श्रद्धा भवति? नमगुरि अत्र तत्र न श्रद्धा अस्ति न च श्रद्धाया प्रतिघातः अस्ति। जीवनं जीवितं श्रद्धा। जीवनं विषपानादौ मनः प्रवृत्तिं प्रतिबध्य गतः। तत्र तु मनः प्रवृत्तेः प्रतिबन्धः जातः, न तु मनः प्रवृत्तेः सम्पूर्तिः वर्तते। उल्लासपूर्वम् मया सम्यक्तया क्षीरं पातव्यम् इति अस्ति वा? इति नास्ति। विषपानादौ तथा भवति वा? न खलु भवति। तथा नास्ति यदि नाम श्रद्धा प्रतीघातार्थः एव नास्ति तर्हि गतिसंज्ञापि न भवति। ज्ञायते? चिन्तनं कर्तव्यम्। अस्तु, अधुना अग्रिमं सूत्रम् अस्माभिः यदा आरब्धम् आसीत् पुरोव्ययम् इति। किं कथयति? पुरः इति अव्ययं गतिसंज्ञकं स्यात्। क्रियायोग एव, क्रियायोगः इत्यपि अनुवर्तते खलु? अपि च नित्यं क्रीडा जीविकयोः इत्यतः नित्यम् इत्यस्य अनुवृत्तेः। पुरस्कृत्य इति कथयति। उदाहरणे पुरस्कृत्य गतिसमासे क्तो लिप्। पुरः नाम अग्रे इत्यस्मिन् अर्थे प्रयुज्यमानम् अव्ययं भवति। नाम अग्रे कृत्वा इत्यर्थः। गतिसंज्ञत्वात् समासः, समासत्वात् त्वो लिप्। एवं खलु? पुरः यद्वर्तते अव्ययं तस्य एव गतिसंज्ञा भवति। अव्ययम् इत्यस्य ग्रहणं यदि न स्यात् तर्हि तु प्रकृते पुरः इति एतादृशः शब्दः अथवा एतादृशं पदम् अन्यत्र यद् अव्ययत्वं न भजते तस्यापि गतिसंज्ञा स्यात्। हरि ओम्। तर्हि चिन्त्येत भवता, नाम पुरः इति अनव्ययमपि भवति वा इति चेत् भवति। कथयति अग्रे, पश्यतु व्याख्याता। पुरं पुरौ पुरः कृत्वा गतः। पश्यतु, द्वितीया विभक्तिः अस्ति एषा। कस्य शब्दस्य? पुर् इति शब्दस्य। तस्य प्रथमा विभक्तिः कथम्? प्रथमा विभक्तिः भवति पूः पुरौ पुरः। द्वितीया विभक्तिः भवति पुरं पुरौ पुरः। पुरं कृत्वा गतः, पुरौ कृत्वा गतः, पुरः कृत्वा गतः। कश्चन जनः वा विधाता वा विश्वकर्मा इत्यादयः वा पुरं कृत्वा एव गतः। पुरस्य निर्माणम् इत्यादिकं कृत्वा किमपि गतः। तर्हि प्रकृते पुरः इति पश्यतु, बहुवचने पुरः इति यद्वर्तते तन्नाव्ययम्। तत्तु पुरशब्दस्य द्वितीया बहुवचनान्तं रूपं वर्तते। अतः सूत्रे अव्ययम् इति ग्रहणं न क्रियेत तर्हि अनव्ययस्यापि पुरः इत्यस्यापि गतिसंज्ञा स्यात्। तथा चेत् तत्रापि समासादिकं कृत्वा पुरस्कृत्य इति स्यात्। अनिष्टप्रयोगः स्यात्, यत्तु नापेक्षितः। ज्ञायते? गुरुजी एकं यथा तत्र सन्धिप्रकरणे पठितं। कुत्र? कस्मिन् वर्णे? सन्धिवर्णे। तत्र तु भिन्नः प्रसङ्गः। तत्रापि गतिसंज्ञा। तत्र तु प्रसङ्गः कः अस्ति भोः? वार्तिकं वदतु। किं वार्तिकम् अस्ति तत्? नमस्पुरसोर्गत्योः नमस्पुरसोर्गत्योः इति। तत्र तु पुरस् इति अव्ययमेव पठितम्। अव्ययमेव अस्ति। अगत्योः इत्युक्तम्। अगत्योः अस्ति। गतिभिन्नयोः नमस् अपि च पुरस् अनयोः तत्र किमपि अस्ति। अगत्योः अस्ति। तत्रैव गत्वा विचारः क्रियते। पुनः तत्र काचित् शङ्का स्यात् तर्हि पार्थक्येन पृच्छ्यताम्।
अस्तु। तर्हि स्पष्टम्। आमां स्पष्टम्। अग्रे सूत्रमस्ति अस्तञ्च। अस्तञ्च पठामः। च अत्र बहुविचारः नास्ति इति कृत्वा समापयामः पठित्वा। अस्तञ्च पठितं किल। अस्तु। अस्तम् इति अव्ययम् अस्ति। च इति अव्ययम्, च इत्यपि अव्ययम् वर्तते। सूत्रे पदद्वयमपि अव्ययम् इत्येव वर्तते। मान्तम्। पुरोव्ययम् इत्यतः अव्ययम् इत्यनुवर्तते। अतः विशेषेण सूत्रार्थं कथयति इति मूले। व्याख्याता कथम् आरभते। पूर्वसूत्रात् अव्ययम् इत्यनुवर्तते, तदा अनुवर्तते इत्याह मान्तम् अव्ययम् इति। अस्तम् इति मान्तम् अव्ययम् गतिसंज्ञकम् स्यात् इति। अस्तम् गतः तिरोधानम् प्राप्य इत्यर्थः। अस्तम् गत्य नाम तिरोधानम् प्राप्य इत्यर्थः। नाम अस्तावस्थां प्राप्य इत्यर्थः। अस्तङ्गतः सूर्यः। नाम सूर्यः अद्य अस्तङ्गत्य प्रभाते पुनः उदेष्यति इति क्वचित् प्रयोगः ज्ञातुं शक्यते। अस्तङ्गत्य प्रातः उदेष्यति तादृशवाक्यस्य अत्र अस्ति एषः कश्चन भागः। तत्र अस्तम् इति अव्ययम् मान्तं वर्तते, तस्य अव्ययस्य गतिसंज्ञा भवति। गतिसंज्ञात्वात् समासः। गम् धातुः ततः त्वा ल्यप्, गम् इत्यस्य म इत्यस्य लोपः भवति। तदेव अनुदात्तोपदेशवनतितनोत्यादि इत्यादि इत्यादि। अवगतं किल। अस्तङ्गतः वदामः तर्हि तत्र सन्धिः अस्ति न। सन्धिरेव। समासोऽपि स्यात् कदाचित्, द्रष्टव्यम्। पश्यति अव्ययम् किम् नाम यत्र अव्ययत्वं भवति अस्तम् इत्यस्य तत्रैव खलु। तत्रैव गतिसंज्ञा, यत्र अव्ययत्वं न भवति तत्र गतिसंज्ञा न। काण्डम् अस्तं कृत्वा प्रक्षिप्तं कृत्वा इत्यर्थः। प्रकृत उदाहरणे अस्तम् इत्यस्य अनव्ययत्वात् गतिसंज्ञा नास्ति, गतिसंज्ञायाः अभावे समासोऽपि नास्ति। एवं खलु इति एतावान् विचारः प्रकृते वर्तते। स्पष्टम्। अग्रे श्वः पठिष्यामः। अद्य एतावदेव भवतु। मङ्गलम्। मुनित्रयम् नमस्कृत्य भक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयम् विरच्यते। भवतु। शुभदिनम्।